रीना मैम गो जाओ। श्री गणेशाय नमः। हरिः ॐ। आनो भद्राः क्रतवो जयन्तो विश्वतो दब्धासो अपरिक्ताः सौद्भिदः देवानो यथा सदमित्रिद्वे असन्नप्रायुः रक्षितारो दिवे दिवे देवानां भद्रासो मते विजूयताम् देवानां गुम्रातिरभिनो निर्वर्तताम् देवानां गुं सत्यमुपसे विनावयम् देवान आयुः प्रतिरयन्तु जीवसे तान्तुरया निविता भूमरे वयं भवं मित्रमदितिं दक्षमशिरम् अजमनं वरुणगुं सोमशिरा श्रेणुतं दिव्याजुगम् तवेशानं दवतस्तस्थुपस्पातन् द्वियन्तिन्त्वमवसे भूमहे वयं भूभारो जटा वेदसाम्यसकृते रक्षिता कायुरदग्धः स्वस्तये स्वस्ति न इन्द्रो बृहस्पतयः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारिक्षो हरिस्तरेभिः स्वस्ति नो बृहस्पतिर्दधातु त्रिपादश्वमारुतः प्रश्निमातरः शुभं धावानो विदते कुजन्मयः अग्निर्जिह्वा मानवः सूर्यचक्षसो विश्वेनो देव अवसादमन्यः भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाजाभिर्जत्राः स्थिररङ्गस्तोवागं सस्तनो वरिकैवरिकं जरायुः शतमेन्नु शरदो अन्तिदेवा जत्रा नश्चक्रा जलसम्पन्नो नाम पुत्रासो जतपितरो भवन्ति मानो मर्यारीरिकता युरन्तो हरिः ॐ। Now, let's begin this beautiful evening with divine blessings. Our talented students are here to invoke Lord